साधनत्वेन दृष्टानां सर्वेषामपि कर्मणां विधिना यः परित्यागः स सन्न्यासः सतां मतः। उपरमयति कर्माणीत्युपरति शब्देन कथ्यते न्यासः। न्यासेन हि सर्वेषां श्रुत्या प्रोक्तो विकर्मणां त्यागः। कर्मणा साध्यमानस्य नित्यत्वं श्रूयते यतः। कर्मणानेन किं नित्य फलेप्सोः परमार्थिनः। उत्पाद्यमाप्यं संस्कार्यं विकार्यं परिगण्यते। चतुर्विधं कर्म साध्यं फलं नान्यदितः परम्। नैतदन्यतरं ब्रह्म कदा भवितुमर्हति। स्वतः सिद्धं सर्वदाप्तं शुद्धं निर्मलमक्रियम्। न चास्य कच्चिज् जनिते त्यागमेन निषिध्यते। कारणं ब्रह्म तस्मात् ब्रह्मणोत्पाद्यमिष्यते। अप्राप्य योस्तु भेदश्चेदाप्त्रा चाप्यमवाप्यते। आप्तृ स्वरूपमेवैतद् ब्रह्मणाप्यं कदाचन। मलिनस्यैव संस्कारो दर्पणादेरिहेष्यते। व्योमवन्नित्यशुद्धस्य ब्रह्मणो नैव संस्क्रिया। केन दुष्टेन युज्येत वस्तु निर्मलमक्रियम्। यद्योगादागतं दोषं संस्कारो विनिवर्तयेत्। निर्गुणस्य गुणाधानमपि नैवोपपद्यते। केवलो निर्गुणश्चेति नैर्गुण्यं श्रूयते यतः। सावयवस्य क्षीरादेर्वस्तुनः परिणामिनः। येन केन विकारित्वं स्यान्नो निष्कर्मवस्तुनः। निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम्। इत्येव वस्तुनस्तत्त्वं श्रुतियुक्तिव्यवस्थितम्। तस्मान्न कर्मसाध्यत्वं ब्रह्मणोऽस्ति कुतश्चन। कर्मसाध्यं त्वनित्यं हि ब्रह्म नित्यं सनातनम्। देहादिक्षीयते लोको यथैवं कर्मणा चितः। तथैवामुष्मिको लोको सञ्चितः पुण्यकर्मणा। कृतकत्वमनित्यत्वे हेतुर्जागर्ति सर्वदा। तस्मादनित्ये स्वर्गादौ पंडितः को नु मुह्यति। जगद्धेतोस्तु नित्यत्वं सर्वेषामपि सम्मतम्। जगद्धेतुत्वमस्यैव भावदीति श्रुतिर्मुहुः। ऐतदात्म्यमिदं सर्वं तत्सत्यमिति च श्रुतिः। अस्यैव नित्यतां ब्रूते जगद्धेतोः सतः स्फुटम्।
न कर्मणा न प्रजया धनेनेति स्वयं श्रुतिः कर्मणो मोक्षहेतुत्वं साक्षादेव निषेधति। प्रत्यग्ब्रह्मविचारपूर्वमुभयो रेकत्वबोधाद्विना कैवल्यं पुरुषस्य सिद्ध्यति परब्रह्मात्मता लक्षणम्। न स्नानैरपि कीर्तनैरपि जपैर्नो कृच्छचान्द्रायणैर्नो वाप्यध्वरयज्ञदाननिगमैर्नो मन्त्रतन्त्रैरपि ज्ञानादेव तु कैवल्यमिति श्रुत्या निगद्यते ज्ञानस्य मुक्तिहेतुत्वमन्यव्यावृत्तिपूर्वकम्। विवेकिनो विरक्तस्य ब्रह्मनित्यत्ववेदिनः तद्भावेच्छोरनित्यार्थे तत्सामग्र्ये कुतो रतिः। तस्मादनित्ये स्वर्गादौ साधनत्वेन चोदितं नित्यं नैमित्तिकं चापि सर्वं कर्म ससाधनम्। मुमुक्षुणा परित्याज्यं ब्रह्मभावमभीप्सुना मुमुक्षोरपि कर्मास्तु श्रवणं चापि साधनम्। हस्तवद्दूयमेतस्य स्वकार्यं साधयिष्यति यथा विजृम्भते दीपो ऋजुकरणकर्मणा तथा श्रवणजो बोधः पुंसो विहितकर्मणा अतः सापेक्षितं ज्ञानमथवापि समुच्चयम्। मोक्षस्य साधनमिति वदन्ति ब्रह्मवादिनः मुमुक्षोर्युज्यते त्यागः कथं विहितकर्मणः इति शङ्का न कर्तव्या मूढवत् पण्डितोत्तमैः। कर्मणः फलमन्यत्तु श्रवणस्य फलं पृथक्। वैलक्षण्यं च सामग्र्योश्चोभयत्राधिकारिणोः कामी कर्मण्यधिकृतो निष्कामी श्रवणे मतः। अर्थी समर्थ इत्यादि लक्षणं कर्मिणो मतं परीक्ष्य लोकानित्यादि लक्षणं मोक्षकाङ्क्षिणः। मोक्षाधिकारी सन्न्यासी गृहस्थः किल कर्मणि कर्मणः साधनं भार्या श्रुवादिपरिग्रहः। नैवान्यसाधनापेक्षा शुश्रूषोस्तु गुरुं विना उपर्युपर्यहङ्कारो वर्धते कर्मणा भृशम्। अहङ्कारस्य विच्छित्तिः श्रवणेन प्रतिक्षणं प्रवर्तकं कर्मशास्त्रं ज्ञानशास्त्रं निवर्तकम् इत्यादि वैपरीत्यं तत् साधने चाधिकारिणोः द्वयोः परस्परापेक्षा विद्यते न कदाचन। सामग्र्योश्चोभयोस्तद्व उभयत्राधिकारिणोः ऊर्ध्वं नयति विज्ञान मदः प्रापयति क्रिया।
कथमन्योन्यसापेक्षा कथं वापि समुच्चयः यथाग्नेस्तृणकूटस्य तेजसस्तिमिरस्य च सहयोगो न घटते तथैव ज्ञानकर्मणोः किमुपकुर्याज्ज्ञानस्य कर्मस्वप्रतियोगिनः यस्य सन्निधिमात्रेण स्वयं न स्फूर्तिमृच्छति कोटीन्धनाद्रिज्वलितोऽपि बह्निरर्कस्य नार्हत्युपकर्तुमीषत् यथा तथा कर्म सहस्रकोटिर्ज्ञानस्य किं नु स्वयमेव लीयते एककर्त्राश्रयौ हस्तौ कर्मण्यधिकृता बुभौ सहयोगस्तयोर्युक्तो न तथा ज्ञानकर्मणोः कर्त्रा कर्तुमकर्तुं वाप्यन्यथा कर्म शक्यते न तथा वस्तुनो ज्ञानं कर्तृतन्त्रं कदाचन यथा वस्तु तथा ज्ञानं प्रमाणेन विजायते नापेक्षते च यत्किञ्चित् कर्म वा युक्तिकौशलम् ज्ञानस्य वस्तुतन्त्रत्वे संशयाद्युदयः कथम् अतो न वास्तवं ज्ञानमिति नो शङ्क्यतां बुधैः प्रमाणासौष्ठववृतं संशयादिन वास्तवं श्रुतिप्रमाणसुष्ठुत्वे ज्ञानं भवति वास्तवम् वस्तुतावत्परं ब्रह्म नित्यं सत्यं ध्रुवं विभु श्रुतिप्रमाणे तज्ज्ञानं स्यादेव निरपेक्षकम् रूपज्ञानं यथा सम्यक् दृष्टौ सत्यां भवेत् तथा श्रुतिप्रमाणे सत्येव ज्ञानं भवति वास्तवम् न कर्म यत्किञ्चिदपेक्षते हि रूपोपलब्धौ पुरुषस्य चक्षुः ज्ञानं तथैव श्रवणादिजन्यं वस्तुप्रकाशे निरपेक्षमेव कर्तृतन्त्रं भवेत् कर्म कर्मतन्त्रं शुभाशुभं प्रमाणतन्त्रं विज्ञानं मायातन्त्रमिदं जगत् विद्यां चाविद्यां चेति सहोक्तिर्यमुपकृता सद्भिः सत्कर्मोपासनयोर्नत्वात्मज्ञानकर्मणोः क्वापि नित्यानित्यपदार्थबोधरहितो यश्चोभयत्रश्रगा द्यर्थानामनुभूतिलग्नहृदयो निर्विण्णबुद्धिर्जनाः तस्यैवास्य जडस्य कर्म विहितं श्रुत्या विरज्याभितो मोक्षेच्छोर्न विधीयते तु परमानन्दार्थिनो धीमतः मोक्षेच्छया यदहरेव विरज्यते सौ न्यासस्तदैव विहितो विदुषो मुमुक्षोः श्रुत्या तयैव परया च ततः सुधीभिः
प्रामाणिकोऽयमिति चेतसि निश्चितव्यः। स्वापरोक्षस्य वेदादेः साधनत्वं निषेधति। नाहं वेदैर्न तपसे इत्यादिना भगवानपि। प्रवृत्तिश्च निवृत्तिश्च द्वे एते श्रुतिगोचरे। प्रवृत्त्या बध्यते जन्तुर्निवृत्त्या तु विमुच्यते। यन्न स्वबन्धोऽभिमतो मूढस्यापि क्वचित् ततः। निवृत्तिः कर्मसन्न्यासः कर्तव्यो मोक्षकाङ्क्षिभिः। न ज्ञानकर्मणोर्यस्मात् सह योगस्तु युज्यते। तस्मात् त्याज्यं प्रयत्नेन कर्म ज्ञानेच्छुना ध्रुवम्। इष्टसाधनता बुद्ध्या गृहीतस्यापि वस्तुनः विज्ञाय फल्गुतां पश्चात् कः पुनस्तत्प्रतीक्षते। उपरति शब्दार्थो ह्युपरमणं पूर्वदृष्टवृत्तिभ्यः। सोऽयं मुख्यो गौणश्चेति च वृत्त्या द्विरूपतां दत्ते। वृत्तेर्दृश्यपरित्यागो मुख्यार्थ इति कथ्यते। गौणार्थः कर्मसन्न्यासः श्रुतेरङ्गतया मतः। पुंसः प्रधानसिद्ध्यर्थ मङ्गस्याश्रयणं ध्रुवम्। कर्तव्यमङ्गहीनं चेत् प्रधानं नैव सिद्ध्यति। सन्न्यसेत्सु विरक्तः सन् निहामुत्रार्थतः सुखात्। अविरक्तस्य सन्न्यासो निष्फलो याज्ययागवत्। सन्न्यस्य तु यतिः कुर्यान्न पूर्वविषयस्मृतिम्। तां तत्स्मरणे तस्य जुगुप्सा जायते यतः। गुरुवेदान्तवाक्येषु बुद्धिर्या निश्चयात्मिका। सत्यमित्येव सा श्रद्धा निदानं मुक्तिसिद्धये। श्रद्धावतामेव सतां पुमर्थः समीरितः सिद्ध्यति नेतरेषाम्। उक्तं सुसूक्ष्मं परमार्थतत्त्वं श्रद्धत्स्व सौम्येति च वक्ति वेदः। श्रद्धाविहीनस्य तु न प्रवृत्तिः। प्रवृत्तिशून्यस्य न साध्यसिद्धिः। अश्रद्धयैवा विहताश्च सर्वे मज्जन्ति संसारमहासमुद्रे। दैवे च वेदे च गुरौ च मन्त्रे तीर्थे महात्मन्यपि भेषजे च। श्रद्धा भवत्यस्य यथा यथान्तः तथा तथा सिद्धिरुदेति पुंसाम्। अस्तीत्येवोपलब्धव्यं वस्तु सद्भावनिश्चयात्। सद्भावनिश्चयस्तस्य श्रद्धया शास्त्रसिद्धया। तस्माच्छ्रद्धा सुसम्पाद्या गुरुवेदान्तवाक्ययोः। मुमुक्षोः श्रद्दधानस्य
फलं सिद्ध्यति नान्यथा। यथार्थवादिता पुंसां श्रद्धा जननकारणो वेदस्येश्वरवाक्यत्वात् यथार्थत्वेन संशयः। मुक्तस्येश्वररूपत्वात् गुरोर्भागपि तादृशी तस्मात् तद्वाक्ययोः श्रद्धा सतां सिद्ध्यति धीमताम्। श्रुत्युक्तार्थावगाहाय विदुषा ज्ञेयवस्तुनि चित्तस्य सम्यगाधानं समाधानमितीर्यते। चित्तस्य साध्यैकपरत्वमेव पुमर्थसिद्धेर्नियमेन कारणम् नैवान्यथा सिद्ध्यति साध्यमीशन् मनः प्रमादे विफलः प्रयत्नः। चित्तं च दृष्टिं करणं तथान्य देकत्र बध्नाति लक्ष्यभेत्ता किञ्चित् प्रमादे सति लक्ष्यभेत्तुर्वाणप्रयोगो विफलो यथा तथा। सिद्धेश्चित्तसमाधान मसाधारणकारणम् यतस्ततो मुमुक्षूणां भवितव्यं सदा मुना। अत्यन्ततीव्रवैराग्यं फललिप्सा महत्तरा तदेतदुभयं विद्यात् समाधानस्य कारणम्। बहिरङ्गं श्रुतिः प्राह ब्रह्मचर्यादिमुक्तये शमादिषट्कमेवैत दन्तरङ्गं विदुर्बुधाः। अन्तरङ्गं हि बलवद् बहिरङ्गाद्यतस्ततः शमादिषट्कं जिज्ञासो रवस्यं भाव्यमान्तरम्। अन्तरङ्गविहीनस्य कृतश्रवणकोटयः न फलन्ति यथा योद्धु रधीरस्यास्त्रसम्पदः। ब्रह्मात्मैकत्वविज्ञानात् यद्विद्वान् मोक्तुमिच्छति संसारपाशबन्धं तन् मुमुक्षुत्वं निगद्यते। साधनानां तु सर्वेषां मुमुक्षामूलकारणो अनिच्छोरप्रवृत्तस्य क्व श्रुतिः क्व नु तत्फलम्। तीव्रमध्यममन्दादि मन्दभेदाश्चतुर्विधाः मुमुक्षा तत्प्रकारोऽपि कीर्त्यते श्रूयतां बुधैः। तापैस्त्रिभिर्नित्यमनेकरूपैः सन्तप्यमानोऽक्षुभितान्तरात्मा परिग्रहं सर्वमनर्थबुद्ध्या जहाति सा तीव्रतरा मुमुक्षा। तापत्रयं तीव्रमवेक्ष्य वस्तु दृष्ट्वा कलत्रं तनयान्विहातुम् मध्ये द्वयोर्लोडनमात्मनो यत् सैषा मता माध्यमिकी मुमुक्षा। मोक्षस्य कालोऽस्ति किमद्य मे त्वरा
भुक्त्वैव भोगान् कृतसर्वकार्यः मुक्त्यै यतिष्येऽहमथेति बुद्धि रेषैव मन्दा कथिता मुमुक्षा मार्गे प्रयातुर्मणिलाभ वन्मे लभेत मोक्षो यदि तर्हि धन्यः इत्याशया मूढधियां मतिर्या सैषाति मन्दाभिमता मुमुक्षा जन्मानेकसहस्रेषु तपसाराधितेश्वरः तेन निःशेषनिर्धूत हृदयस्थितकल्मषः शास्त्रविद्गुणदोषज्ञो भोग्यमात्रे विनिस्पृहः नित्यानित्यपदार्थज्ञो मुक्तिकामो दृढव्रतः निष्टप्तमग्निना पात्रमुद्वास्य त्वरया यथा जहाति गेहं तद्वच्च तीव्रमोक्षेच्छया द्विजः स एव सद्यस्तरति संश्रितिं गुर्वनुग्रहात् यस्तु तीव्रमुमुक्षुः स्यात् स जीवन्नेव मुच्यते जन्मान्तरे मध्यमस्तु तदन्यस्तु युगान्तरे चतुर्थ कल्पकोट्याम्ब नैव बन्धाद् विमुच्यते नृजन्मजन्तोरतिदुर्लभं विदु ततोऽपि पुंस्त्वं च ततो विवेकः लब्ध्वा तदेतत्त्रितयं महात्मा यतेतमुक्त्यै सहसा विरक्तः पुत्रमित्रकलत्रादि सुखं जन्मनि जन्मनि मर्त्यत्वं पुरुषत्वं च विवेकश्च न लभ्यते लब्ध्वा सुदुर्लभतरं नरजन्म जन्तु तत्रापि पौरुषमतः सदसद्विवेकम् सम्प्राप्य चैहिकसुखाभिरतो यदि स्याद् धिक्तस्य जन्म कुमतेः पुरुषाधमस्य खादते मोदते नित्यं शुनकः सूकरः खरः तेषामेषां विशेषः को वृत्तिर्येषां तु तैः समा यावन्नाश्रयते रोगो यावन्नाक्रमते जरा यावन्नधीर्विपर्येति यावन्मृत्युं न पश्यते तावदेव नरः स्वस्थः सारग्रहणतत्परः विवेकी प्रयतेताशु भवबन्धविमुक्तये देवर्षिपितृमर्त्यर्णा बन्धमुक्तास्तु कोटिशः भवबन्धविमुक्तस्तु यः कश्चिद् ब्रह्मवित्तमाः अन्तर्बन्धेन बद्धस्य किं बहिर्बन्धमोचनैः तदन्तर्बन्धमुक्त्यर्थं क्रियतां कृतिभिः कृतिः कृतिर्पर्यवसानैव मता तीव्रमुमुक्षुता अन्या तु रञ्जना मात्रा यत्र नो दृश्यते कृतिः गेहादि सर्वमपहाय लघुत्वं
सत्त्वबुद्ध्या सौख्येच्छया स्वपतिनान् लमा विविक्षोः कान्ताजनस्य नियता सुदृढा त्वराया सैषा फलान्तगमने करणं मुमुक्षोः नित्यानित्यविवेकश्च देह क्षणिकतामतिः मृत्योर्भीतिश्च तापश्च मुमुक्षा वृद्धिकारणम् शिरो विवेकः स्त्वत्यन्तं वैराग्यं वपुरुच्यते शमादयः षडङ्गानि मोक्षेच्छा प्राणयिष्यते ईदृशाङ्गसमायुक्तो जिज्ञासुर्युक्तिको विदः शूरो मृत्युं निहन्त्येव सम्यग्ज्ञानासिना ध्रुवम् उक्तसाधनसम्पन्नो जिज्ञासुर्यतिरात्मनः जिज्ञासायै गुरुं गच्छेत् समित्पाणिर्नयोज्ज्वलः श्रोत्रियो ब्रह्मनिष्ठो यः प्रशान्तः समदर्शनः निर्ममो निरहङ्कारो निर्द्वन्द्वो निष्परिग्रहः अनपेक्षः शुचिर्दक्षः करुणामृतसागरः एवं लक्षणसम्पन्नः स गुरुर्ब्रह्मवित्तमः उपासाद्यः प्रयत्नेन जिज्ञासोः स्वार्थसिद्धये जन्मानेकशतैः सदादरयुजा भक्त्या समाराधितो भक्तैर्वैदिकलक्षणेन विधिना सन्तुष्ट ईशः स्वयं साक्षात् श्रीगुरुरूपमेत्य कृपया दृग्गोचरः सन् प्रभुः तत्त्वं साधु विबोध्य तारयति तान् संसारदुःखार्णवात् अविद्याहृदयग्रन्थि विमोक्षोऽपि भवेद्यतः तमेव गुरुशब्दार्थ वेदिनः शिव एव गुरुः साक्षात् गुरुरेव शिवः स्वयं उभयोरन्तरं किञ्चिन्न द्रष्टव्यं मुमुक्षुभिः बन्धमुक्तं ब्रह्मनिष्ठं कृतकृत्यं भजेद्गुरुं यस्य प्रसादात् संसारसागरो गोष्पदायते शुश्रूषया सदा भक्त्या प्रणामैर्विनयोक्तिभिः प्रसन्नं गुरुमासाद्य प्रष्टव्यं ज्ञेयमात्मनः भगवन् करुणासिन्धो भवसिन्धोर्भवांस्तरिः यमाश्रित्याश्रमेणैव परं गता बुधाः जन्मान्तरकृतानन्द पुण्यकर्मफलोदयः अद्य सन्निहितो यस्मात् त्वत्कृपापात्रमस्म्यहम् सम्प्रीतिमक्ष्णोर्वदनप्रसाद मानन्दमन्तः करणस्य सद्यः विलोकनं ब्रह्मविदस्तनोति छिनत्ति मोहं सुगतिं व्यनक्ति
हुताशनानां शशिनामिनानामप्यर्बुदं वापि नयन्निहन्तुं शक्नोति तद्ध्वान्तमनन्तमान्तरं हन्त्यात्मवेत्ता सकृदीक्षणेन दुष्पारे भवसागरे जनिमृतिव्याध्यादिदुःखोत्कटे घोरे पुत्रकलत्रमित्रबहुलग्राहाकरे भीकरे कर्मोत्तुङ्गतरङ्गभङ्गनिकरैराकृष्यमाणो मुहुः यातायातगतिभ्रमेण शरणं किञ्चिन्न पश्याम्यहम् केन वा पुण्यशेषेण तव पादाम्बुजद्वयं दृष्टवानस्मि मामार्दं मृत्योस्त्राहि दयादृशा वदन्तमेवं तं शिष्यं दृष्ट्यैव दयया गुरुः दद्यादभयमेतस्मै मा भैष्टेति मुहुर्मुहुः विद्वन्मृत्युभयं जहीहि भवतो नास्त्येव मृत्युः क्वचिन्नित्यस्य द्वयवर्जितस्य परमानन्दात्मनो ब्रह्मणः भ्रान्त्या किञ्चिदवेक्ष्य भीतमनसा मिथ्या त्वया कथ्यते मां त्राहीति सुप्तवत्प्रलपनं शून्यात्मकं ते मृषा निद्रागाढतमोवृतः किल जनस्वप्ने भुजङ्गादिना ग्रस्तं स्वं समवेक्ष्य यत्प्रलपति त्रासाद्धतोऽस्मीत्यलम् आप्तेन प्रतिबोधितः करतलेनाताड्यपृष्ठस्वयं किञ्चिन्नेति वदित्यमुष्यवचनं स्यात् तत्किमर्थं वद रज्जोस्तु तत्त्वमनवेक्ष्य गृहीतसर्प भावः पुमानयमहिर्बसतीति मोहात् आक्रोशति प्रतिबिभेति च कम्पते तन् मिथ्यैव नात्र भुजगोऽस्ति विचार्यमाणे तद्वत्त्वयाप्यात्मनमुक्तमेतज्जन्माप्यय व्याधि जरादिदुःखम् मृषैव सर्वं भ्रमकल्पितं ते सम्यग् विचार्यात्मनि मुञ्च भीतिम् भवाननात्मनो धर्मा नात्मन्यारोप्य शोचते तदज्ञानकृतं सर्वं भयं त्यक्त्वा सुखी भव। शिष्यः श्रीमद्भिरुक्तं सकलं मृषेति दृष्टान्त एवाह्युपपद्यते तत् दाष्टान्तिकेनैव भवादिदुःखं प्रत्यक्षतः सर्वजनप्रसिद्धम् प्रत्यक्षेणानुभूतार्थः कथं मिथ्यात्वमर्हति चक्षुषो विषयं कुम्भं कथं मिथ्या करोम्यहम् विद्यमानस्य मिथ्यात्वं कथं नु घटते प्रभो प्रत्यक्षं खलु सर्वेषां प्रमाणं प्रस्फुटार्थकम् मर्त्यस्य मम जन्मादि दुःखभाजोऽल्पजीविनः
ब्रह्मत्वमपि नित्यत्वं परमानन्ददा कथम्। क आत्मा कस्त्वनात्मा च किमु लक्षणमेतयोः। आत्मन्यनात्मधर्माणामारोपः क्रियते कथम्। किमज्ञानं तदुत्पन्ना भयत्यागोऽपि वा कथम्। किमु ज्ञानं तदुत्पन्ना सुखप्राप्तिश्च वा कथम्। सर्वमेतद्यथा पूर्वं करामलकवत्स्फुटम् प्रतिपादय मे स्वामिन् श्रीगुरो करुणानिधे। श्रीगुरुः धन्यः कृतार्थस्त्वमहो विवेकः शिवप्रसादस्तव विद्यते महान्। विसृज्य तु प्राकृतलोकमार्गम् ब्रह्मावगन्तुं यतसे यतस्त्वम्। शिवप्रसादेन विना न सिद्धिः शिवप्रसादेन विना न बुद्धिः। शिवप्रसादेन विना न युक्तिः शिवप्रसादेन विना न मुक्तिः। यस्य प्रसादेन विमुक्तसङ्गाः शुकादयः संश्रुतिबन्धमुक्ताः। तस्य प्रसादो बहुजन्मलभ्यो भक्त्यैकगम्यो भवमुक्तिहेतुः। विवेको जन्तूनां प्रभवति जनिष्येव बहुषु। प्रसादादेवैषाद्बहुसुकृत पाकोदयवशात्। यतस्तस्मादेव त्वमपि परमार्थावगमने कृतारम्भः पुंसा मिदमिह विवेकस्य तु फलम्। मर्त्यत्वसिद्धेरपि पुंस्त्वसिद्धेर्विप्रत्वसिद्धेश्च विवेकसिद्धेः। वदन्ति मुख्यं फलमेव मोक्षं व्यर्थं समस्तं यदि चेन्न मोक्षः। प्रश्नः समीचीनतरं स्तवायं यदात्मतत्त्वावगमे प्रवृत्तिः। ततस्तवैतत्सकलं समूलं निवेदयिष्यामि मुदा शृणुष्व। मर्त्यत्वं त्वयि कल्पितं भ्रमवशात् तेनैव जन्मादयः। तत्सम्भावितमेव दुःखमपि ते नो वस्तुतस्तन्मृषा। निद्रामोहवशादुपागतसुखं दुःखं च किं नु त्वया। सत्यत्वेन विलोकितं क्वचिदपि ब्रूहि प्रबोधागमे। नाशेषलोकैरनुभूयमानः प्रत्यक्षतोऽयं सकलः प्रपञ्चः। कथं मृषा स्यादिति शङ्कनीयं विचारशून्येन विमुह्यता त्वया। दिवान्धदृष्टेस्तु दिवान्धकारः प्रत्यक्षसिद्धोऽपि स किं यथार्थः। तद्वद् भ्रमेणावगतः पदार्थो भ्रान्तस्य सत्यः सुमतेर्मृषैव। घटोऽयमित्यत्र घटाभिधानः प्रत्यक्षतः
कश्चिदुदेति दृष्टेः विचार्यमाणे स तु नास्ति तत्र मृदस्ति तद्भावविलक्षणा सा प्रादेशमात्रः परिदृश्यतेऽर्कः शास्त्रेण सन्दर्शितलक्षयोजनः मानान्तरेण क्वचिदेति बाधां प्रत्यक्षमप्यत्र हि न व्यवस्था तस्मात् त्वदीयं भ्रमतः प्रतीतं मृषैव नो सत्यमवेहि साक्षात् ब्रह्मत्वमेवासि सुखस्वरूपं त्वत्तो न भिन्नं विचिनुष्व बुद्धौ लोकान्तरे वात्र गुहान्तरे वा तीर्थान्तरे कर्म परम्परान्तरे शास्त्रान्तरे नास्त्यनुपश्यतामिह स्वयं परं ब्रह्म विचार्यमाणे तत्त्वमात्मस्थमज्ञात्वा मूढः शास्त्रेषु पश्यति गोपः कक्षगतं छागं यथा कूपेषु दुर्मतिः स्वमात्मानं परं मत्वा परमात्मानमन्यथा विमृग्यते पुनः स्वात्मा बहिः कोशेषु पंडितैः विस्मृत्य वस्तुनस्तत्त्वा मध्यारोप्य च वस्तुनि अवस्तुतां च तद्धर्मान्मुधा शोचति नान्यथा आत्मानात्मविवेकं ते वक्ष्यामि शृणु सादरं यस्य श्रवणमात्रेण मुच्यते नात्मबन्धनात् इत्युक्त्वाभिमुखीकृत्य शिष्यं करुणया गुरुः अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्चयन् सम्यक् प्राबोधयत्तत्त्वं शास्त्रदृष्टेन वर्त्मना सर्वेषामुपकाराय तत्प्रकारोऽत्र दर्श्यते वस्त्वारोपो यः सोऽध्यारोप इतीर्यते असर्पभूते रज्ज्वादौ सर्पत्वारोपणं यथा वस्तुतावत्परं ब्रह्म सत्यज्ञानादिलक्षणम् इदमारोपितं यत्र भाति खे नीलतादिवत् तत्कारणं यदज्ञानं सकार्यं सद्विलक्षण अवस्त्वित्युच्यते सद्भिर्यस्य बाधा प्रदृश्यते अवस्तु तत्प्रमाणैर्यद् बाध्यते शुक्तिरौप्यवत् न बाध्यते यत्तद्वस्तु त्रिषु कालेषु शुक्तिवत् शुक्तेर्बाधा न खल्वस्ति रजतस्य यथा तथा अवस्तु संगितं यत्तद् जगदध्यासकारणम् सदसद्भ्यामनिर्वाच्य मज्ञानं त्रिगुणात्मकं वस्तुतत्त्वावबोधैकबाध्यं तद्भावलक्षणम् मिथ्यासम्बन्धतस्तत्र ब्रह्मण्याश्रित्य तिष्ठति मणौ शक्तिर्यथा तद्वन्नैतदाश्रयदूषकम् सद्भावे लिङ्गमेतस्य कार्यमेतच्चराचरं मानं श्रुतिः
स्मृतिश्चाज्ञोऽहमित्यानुभवोऽपि च। अज्ञानं प्रकृतिः शक्तिरविद्येति निगद्यते तदेतत् सन्न भवति नासद्वा शुक्तिरौप्यवत्। सतो भिन्नमभिन्नं वा न दीपस्य प्रभा यथा न सावयवमन्यद्वा बीजस्याङ्कुरवत् क्वचित्। अत एतदनिर्वाच्य मिथ्येव कवयो विदुः समष्टिव्यष्टिरूपेण द्विधा ज्ञानं निगद्यते। नानात्वेन प्रतीतानामज्ञानानामभेदतः एकत्वेन समष्टिः स्याद् भूरुहाणां वनं यथा। इयं समष्टिरुत्कृष्टा सत्त्वांशोत्कर्षतः पुरा मायेति कथ्यते तज्ञैः शुद्धसत्त्वैकलक्षणा। मायोपहितचैतन्यं साभासं सत्त्वबृंहितं सर्वज्ञत्वादिगुणकं सृष्टिस्थित्यन्तकारणम्। अव्याकृतं तदव्यक्तमीश इत्यपि गीयते। सर्वशक्तिगुणोपेतः सर्वज्ञानावभासकः। स्वतन्त्रः सत्यसङ्कल्पः सत्यकामः स ईश्वरः। तस्यैतस्य महाविष्णोर्महाशक्तेर्महीयसः। सर्वज्ञत्वेश्वरत्वादि कारणत्वान्मनीषिणः कारणं वपुरित्याहुः समष्टिं सत्त्वबृंहितम्। आनन्दप्रचुरत्वेन साधकत्वेन कोशवत् सैषानन्दमयः कोश इतीशस्य निगद्यते। सर्वोपरमहेतुत्वात् सुषुप्तिस्थानमिष्यते। प्राकृतः प्रलयो यत्र श्राव्यते श्रुतिभिर्मुहुः। अज्ञानं व्यष्ट्यभिप्रायादनेकत्वेन भिद्यते। अज्ञानवृत्तयो नाना तत्तद्गुणविलक्षणाः। वनस्य व्यष्ट्यभिप्रायाद् भूरुहा इत्यनेकता यथा तथैवाज्ञानस्य व्यष्टितः स्यादनेकता। व्यष्टिर्मलिनसत्त्वैषा रजसा तमसा युता ततो निकृष्टा भवति योपाधिः प्रत्यगात्मनः। चैतन्यं व्यष्ट्यवच्छिन्नं प्रत्यगात्मेति गीयते। साभासं व्यष्ट्युपहितं सत्तादात्म्येन तद्गुणैः। अभिभूतः स एवात्मा जीव इत्यभिधीयते। किञ्चित् ज्ञत्वानीश्वरत्व संसारित्वादिधर्मवान्। अस्य व्यष्टिरहङ्कार कारणत्वेन कारणं वपुस्तत्राभिमान्यात्मा प्राज्ञ इत्युच्यते बुधैः। प्राज्ञत्वमस्यैकाज्ञान भासकत्वेन सम्मतं। व्यष्टेर्निकृष्टत्वेनास्य नानेकाज्ञानभासकम्।
स्वरूपाच्छादकत्वेनाप्यानन्द प्रचुरत्वतः कारणं वपुरानन्दमयः कोश इतीर्यते। अस्यावस्था सुषुप्तिः स्याद् यत्रानन्दः प्रकृष्यते एषोऽहं सुखमस्वाप्सं न तु किञ्चिदवेदिशम्। इत्यानन्दसमुत्कर्षः प्रबुद्धेषु प्रदृश्यते समष्टेरपि च व्यष्टे रुभयोर्वनवृक्षवत्। अभेद एव नो भेदो जात्येकत्वेन वस्तुतः अभेद एव ज्ञातव्यस्तथेष प्राज्ञयोरपि। सत्युपाध्योरभिन्नत्वे क्वाभेदस्तद्विशिष्टयोः एकीभावेतरङ्गाभ्यो को भेदः प्रतिबिम्बयोः। अज्ञानतदवच्छिन्ना भासयोरुभयोरपि आधारं शुद्धचैतन्यं यत्तत्तुर्यमितीर्यते। एतदेवाविविक्तं स दुपाधिभ्यां च तद्गुणैः महावाक्यस्य वाच्यार्थो विविक्तं लक्ष्य इष्यते। अनन्तशक्तिसम्पन्नो मायोपाधिक ईश्वरः ईक्षामात्रेण सृजति विश्वमेतच्चराचरम्। अद्वितीयस्वमात्रोऽसौ निरुपादान ईश्वरः स्वयमेव कथं सर्वं सृजतीति न शङ्क्यताम्। निमित्तमप्युपादानं स्वयमेव भवन् प्रभुः चराचरात्मकं विश्वं सृजत्यवतिलुम्पति। स्वप्राधान्येन जगतो निमित्तमपि कारणम् उपादानं ततोपाधि प्राधान्येन भवत्ययम्। यथा लूता निमित्तं च स्वप्रधानतया भवेत् स्वशरीरप्रधानत्वे नोपादानं तथेश्वरः। तमप्रधानप्रकृति विशिष्टात् परमात्मनः अभूत्सकाशादाकाश माकाशाद्वायुरुच्यते। वायोरग्निस्तथैवाग्ने रापोद्भ्यः पृथिवी सक्रमात् शक्तेस्तमः प्रधानत्वं तत्कार्ये जाड्यदर्शनात्। आरम्भन्ते कार्यगुणान्ये कारणगुणा हि ते एतानि सूक्ष्मभूतानि भूतमात्रा अपि क्रमात्। एतेभ्यः सूक्ष्मभूतेभ्यः सूक्ष्मदेहा भवन्त्यपि स्थूलान्यपि च भूतानि चान्योन्यांशो विमेलनात्। अपञ्चीकृतभूतेभ्यो जातं सप्तदशाङ्गकं संसारकारणं लिङ्गमात्मनो भोगसाधनम्। श्रोत्रादिपञ्चकं चैव भागादीनां च पञ्चकं प्राणादिपञ्चकं बुद्धि मनसि लिङ्गमुच्यते।
श्रोत्रत्वच्चक्षुर्जिह्वाघ्राणानि पञ्चजातानि आकाशादीनां सत्त्वांशेभ्यो धेन्द्रियाण्यनुक्रमतः आकाशादिगताः पञ्च सात्विकांशाः परस्परं मिलित्वैवान्तःकरणमभवत् सर्वकारणम् प्रकाशकत्वादेतेषां सात्विकांशत्वमिष्यते प्रकाशकत्वं सत्त्वस्य स्वच्छत्वेन यतस्ततः तदन्तःकरणं वृत्ति भेदेन स्याच्चतुर्विधम् मनोबुद्धिरहङ्कारश्चित्तं चेति तदुच्यते संकल्पान्मन इत्याहुर्बुद्धिरर्थस्य निश्चयात् अभिमानादहङ्कारश्चित्तमर्थस्य चिन्तनात् मनस्यपि च बुद्धौ च चित्ताहङ्कारयोः क्रमात् अन्तर्भावोऽत्र बोद्धव्यो लिङ्गलक्षणसिद्धये चिन्तनं च मनोधर्मः संकल्पादिर्यथा तथा अन्तर्भावो मनस्यैव सम्यक् चित्तस्य सिद्ध्यति देहादावहमित्येव भावो दृढतरो धियः दृश्यते हङ्कृतेस्तस्मादन्तर्भावोऽत्र युज्यते तस्मादेव तु बुद्धेः कर्तृत्वं तदितरस्य करणत्वं सिद्ध्यत्यात्मन उभयाद्विद्यात् संसारकारणं मोहात् विज्ञानमयकोशः स्यात् बुद्धिर्ज्ञानेन्द्रियैः सह विज्ञानप्रचुरत्वेनाप्याच्छादकतयात्मनः विज्ञानमयकोशोऽयमिति विद्वद्भिरुच्यते अयं महानहङ्कारो वृत्तिमान् कर्तृलक्षणः सर्वसंसारनिर्बोधा विज्ञानमयशब्दभाक् अहं ममेत्येव सदाभिमानम् देहेन्द्रियादौ कुरुते गृहादौ जीवाभिमानः पुरुषोऽयमेव कर्ता च भोक्ता च सुखी च दुःखी स्ववासना प्रेरित एव नित्यं करोति कर्मोभयलक्षणं च भुङ्क्ते तदुत्पन्नफलं विशिष्टं सुखं च दुःखं च परत्र चात्र नानायोनिसहस्रेषु जायमानो मुहुर्मुहुः म्रियमाणो भ्रमत्येष जीवः संसारमण्डले मनोमयः कोशो भवेज्ञानेन्द्रियैः सह प्राचुर्यं मनसो यत्र दृश्यते सौ मनोमयः चिन्ता विषादहर्षाद्याः कामाद्या अस्य वृत्तयः मनुते मनसैवैष फलं कामयते बहिः यतते कुरुते भुङ्क्ते तन्मनः सर्वकारणम् मनोह्यमुष्य प्रवणस्य हेतु रन्तर्बहिश्चार्थमनेन वेत्ति शृणोति जिघ्रत्यमुनैव चेक्षते वक्ति स्पृशत्यत्ति करोति सर्वम्
बन्धश्च मोक्षो मनसैव पुंसा मर्थोऽप्यनर्थोऽप्यमुनैव सिद्ध्यति शुद्धेन मोक्षो मलिनेन बन्धो विवेकतोऽर्थोऽप्यविवेकतोऽन्यः रजस्तमोभ्यां मलिनं त्वशुद्ध मज्ञानजं सत्त्वगुणेन रिक्तं मनस्तमो दोषसमन्वितत्वा जडत्वमोहालसता प्रमादैः तिरस्कृतं सन्न तु वेत्ति वास्तवं पदार्थतत्त्वं ह्युपलभ्यमानम् रजो दोषैर्युक्तं यदि भवति विक्षेपकगुणैः प्रतीपैः कामाद्यैरनिशमभिभूतं व्यथयदे कथंचित् सूक्ष्मार्था भगति मदबिभ्राम्यति भृशम् मनोदीपो यद्वत् प्रबलमरुता ध्वस्तमहिमा ततो मुमुक्षुर्भवबन्धमुक्त्यै रजस्तमोभ्यां च तदीयकार्यैः वियोज्य चित्तं परिशुद्धसत्त्वं प्रियं प्रयत्नेन सदैव कुर्यात् गर्भावासजनिप्रणाशनजरा व्याध्यादिषु प्राणिनां यद्दुःखं परिदृश्यते जनरके तच्चिन्तयित्वा मुहुः दोषानेव विलोक्य सर्वविषयेष्वाशां विमुच्याभित चित्तग्रन्थिविमोचनाय सुमतिः सत्त्वं समालम्बताम् यमेषु निरतो यस्तु नियमेषु च यत्नतः विवेकिनस्तस्य चित्तं प्रसादमधिगच्छति आसुरीं सम्पदं त्यक्त्वा भजेद्यो दैवसम्पदं मोक्षैककाङ्क्षया नित्यं तस्य चित्तं प्रसीदते परद्रव्य परद्रोह परनिन्दा परस्त्रियः नालम्बते मनो यस्य तस्य चित्तं प्रसीदते आत्मवत् सर्वभूतेषु यः समत्वेन पश्यति सुखं दुःखं विवेकेन तस्य चित्तं प्रसीदते अत्यन्तं श्रद्धया भक्त्या गुरुमीश्वरमात्मने यो भजत्यनिशं क्षान्तस्तस्य चित्तं प्रसीदति शिष्टान्नमीशार्चनमार्यसेवां तीर्थाटनं स्वाश्रमधर्मनिष्ठाम् यमानुशक्तिं नियमानुवृत्तिं चित्तप्रसादाय वदन्ति तज्ज्ञाः कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविधायिनां पूतिपर्युषितादीनां त्यागः सत्त्वाय कल्पते श्रुत्या सत्त्वपुराणानां सेवया सत्त्ववस्तुनः अनुवृत्त्या च साधूनां सत्त्ववृत्तिः प्रजायते यस्य चित्तं निर्विषयं हृदयं यस्य शीतलं तस्य मित्रं जगत्सर्वं तस्य मुक्तिः करस्थिता
हितपरिमितभोजी नित्यमेकान्तसेवी सकृदुचित हितोक्तिः स्वल्पनिद्राविहारः अनुनियमनशीलो यो भयुत्युक्तकाले सलवत इह शीघ्रं साधुचित्तप्रसादम् चित्तप्रसादेन विनावगन्तुं बन्धं न शक्नोति परात्मतत्त्वम् तत्त्वावगत्या तु विना विमुक्तिर्न सिद्ध्यति ब्रह्मसहस्रकोटिषु मनः प्रसादः पुरुषस्य बन्धो मनः प्रसादो भवबन्धमुक्तिः मनः प्रसादाधिगमाय तस्मान् मनो निरासं विदधीत विद्वान् पञ्चानामेव भूतानां रजोंशेभ्यो भवन् क्रमात् वाक्पाणिपादपायूपस्थानि कर्मेन्द्रियाण्यनु समस्तेभ्यो रजोंशेभ्यो व्योमादीनां क्रियात्मकाः प्राणादयः समुत्पन्नाः पञ्चाप्यान्तरवायवः प्राणः प्राग्गमनेन स्यादपानो वाग्गमनेन च व्यानस्तु विश्वगमनादुत्क्रान्त्योदानयिष्यते अशितान्नरसादीनां समीकरणधर्मतः समान इत्यभिप्रेतो वायुर्यस्तेषु पञ्चमः क्रियैव दिश्यते प्रायः प्राणकर्मेन्द्रियेष्वलम् ततस्तेषां रजोंशेभ्यो जनिरङ्गीकृता बुधैः राजसीं तु क्रियाशक्तिं तमःशक्तिं जडात्मिकां प्रकाशरूपिणीं सत्त्वशक्तिं प्राहुर्महर्षयः एते प्राणादयः पञ्चकर्मेन्द्रियैः सह भवेत् प्राणमयः कोशः स्थूलो येनैव चेष्टते यद्यन्निष्पाद्यते कर्म पुण्यं वा पापमेव वा भागादिभिश्च वपुषा तत्प्राणमयकर्तृकम् वायुनोच्चालितो वृक्षो नानारूपेण चेष्टते तस्मिन् विनिश्चले सोऽपि निश्चलः स्याद्यथा तथा प्राणकर्मेन्द्रियैर्देहः प्रेर्यमाणः प्रवर्तते नानाक्रियासु सर्वत्र विहितादिषु कोशत्रयं मिलित्वैतद् वपुः स्यात् सूक्ष्ममात्मनः अतिसूक्ष्मतया लीन स्यात्मनो गमकत्वतः लिङ्गमित्युच्यते स्थूलापेक्षया सूक्ष्ममिष्यते सर्वं लिङ्गवपुर्जात मेकधी विषयत्वतः समष्टिः स्यात्तरुगणः सामान्येन वनं यथा एतत्समष्ट्युपहितं चैतन्यं सफलं जगुः हिरण्यगर्भः सूत्रात्मा प्राण इत्यपि पंडिताः हिरण्मये बुद्धिगर्भे प्रचकास्ति हिरण्यवत् हिरण्यगर्भ इत्यस्य
व्यपदेशस्ततो मतः समस्तलिङ्गदेहेषु सूत्रवन्मणिपङ्क्तिषु व्याप्य स्थितत्वात् सूत्रात्मा प्राणनात् प्राण उच्यते नैकधी विषयत्वेन लिङ्गं व्यष्टिर्भवत्यथ यदेतद्व्यष्ट्युपहितं चिदाभाससमन्वितं चैतन्यं तैजस इति निगदन्ति मनीषिणः तेजोमयान्तःकरणो पादित्वेनैष तेजसः स्थूलात् सूक्ष्मतया व्यष्टिरस्य सूक्ष्मवपुर्मतौ अस्य जागरसंस्कारमयत्वाद् वपुरुच्यते स्वप्ने जागरकालीन वासनापरिकल्पितान् तैजसो विषयान् भुङ्क्ते सूक्ष्मार्थान् सूक्ष्मवृत्तिभिः समष्टेरपि च व्यष्टेः सामान्येनैव पूर्ववत् अभेद एव ज्ञातव्यो जात्यैकत्वे कुतोऽभिधा द्वयोरुपाध्योरेकत्वे तयोरप्यभिमानिनोः सूत्रात्मनस्तैजसस्याप्यभेदः पूर्ववन्मतः एवं सूक्ष्मप्रपञ्चस्य प्रकारः शास्त्रसम्मतः अथ स्थूलप्रपञ्चस्य प्रकारः कथ्यते शृणु तान्येव सूक्ष्मभूतानि व्योमादीनि परस्परं पञ्चीकृतानि स्थूलानि भवन्ति शृणु तत्क्रमम् खादीनां भूतमेकैकं सममेव द्विधा द्विधा विभज्य भागं तत्राद्यं त्यक्त्वा भागं द्वितीयकम् चतुर्धासु विभज्यात् तमेकैकं विनिक्षिपेत् चतुर्णां प्रथमे भागे क्रमेण स्वार्धमन्तरा ततो व्योमादिभूतानां भागाः पञ्च भवन्ति ते स्वस्वार्धभागेनान्येभ्यः प्राप्तं भागचतुष्टयम् संयोज्य स्थूलतां यान्ति व्योमादीनि यथाक्रमम् अमुष्य पञ्चीकरणस्याप्रामाण्यं न शङ्क्यताम् उपलक्षणमस्यापि तत्त्रिवित्करणश्रुतिः पञ्चानामपि भूतानां श्रूयतेऽन्यत्र सम्भवः ततः प्रामाणिकम् पञ्चीकरणं मन्यतां बुधैः प्रत्यक्षादिविरोधस्यादन्यथा क्रियते यदि आकाशवायोर्धर्मस्तु बन्यादाबुपलभ्यते यथा तथाकाशवायोर्नाग्न्यादेर्धर्म ईक्ष्यते अतो प्रामाणिकमिति न किञ्चिदपि चिन्त्यताम् खांशव्याप्तिश्चखव्याप्तिर्विद्यते पावकादिषु तेनोपलभ्यते शब्दः कारणस्यातिरेकतः तथा नभस्वतो धर्मोऽप्यज्ञादावुपलभ्यते न तथा विद्यते व्याप्तिर्बन्यादेः नभस्वतोः
सूक्ष्मत्वादंशगव्याप्तस्तद्धर्मो नोपलभ्यते कारणस्यानुरूपेण कार्यं सर्वत्र दृश्यते तस्मात् प्रामाण्यमेष्टव्यं बुधैः पञ्चीकृतेरपि अनेनोद्भूतगुणकं भूतं वक्ष्येऽवधारय शब्दैकगुणमाकाशं शब्दस्पर्शो गुणो निलः तेजः शब्दस्पर्शरूपैर्गुणवत्कारणं क्रमात् आपश्चतुर्गुणः शब्द स्पर्शरूपरसैः क्रमात् एतैश्चतुर्भिर्गन्धेन सह पञ्चगुणामही आकाशांशतया श्रोत्रं शब्दं गृह्णाति तद्गुणम् त्वं मारुतांशकतया स्पर्शं गृह्णाति तद्गुणम् तेजोंशकतया चक्षुरूपं गृह्णाति तद्गुणम् अवंशकतया जिह्वा रसं गृह्णाति तद्गुणम् भूम्यंशकतया घ्राणं गन्धं गृह्णाति तद्गुणम् करोति खांशकतया वाक्शब्दोच्चारणक्रियां वायुवंशकतया पादौ गमनादिक्रियापरौ तेजोंशकतया पाणि बह्न्याद्यर्चनतत्परौ जलांशकतयोपस्थो रेतो मूत्रो विसर्गकृत् भूम्यंशकतया पायुः कठिनं मलमुत्सृजेत् श्रोत्रस्य दैवतं दिक् स्यात् त्वचो वायुर्दृशो रविः जिह्वाया वरुणो दैवं घ्राणस्य त्वश्विना बुभौ वाचोऽग्निर्हस्तयोरिन्द्रः पादयोस्तु त्रिविक्रमः पायोर्मृत्युरुपस्थस्य त्वधिदैवं प्रजापतिः मनसो दैवतं चन्द्रो बुद्धेर्दैवं बृहस्पतिः रुद्रस्त्वहङ्कृतेर्दैवं क्षेत्रज्ञश्चित्तदैवतं दिगाद्या देवताः सर्वाः खादिसत्त्वांशसम्भवाः संहिता इन्द्रियस्थाने ष्विन्द्रियाणां समन्ततः निगृह्यत्यनुगृह्णन्ति प्राणिकर्मानुरूपतः शरीरकरणग्रामा प्राणाहमधिदेवताः पञ्चैते हेतवः प्रोक्ता निष्पत्तौ सर्वकर्मणाम् कर्मानुरूपेण गुणोदयो भवेत् गुणानुरूपेण मनः प्रवृत्तिः मनोनुवृत्तैरुभयात्मकेन्द्रियैर्निवर्त्यते पुण्यमपुण्यमत्र करोति विज्ञानमयोभिमानं कर्ताहमेवेति तदात्मना स्थितः आत्मा तु साक्षी न करोति किञ्चिन्न कारयत्येव तटस्थवत् सदा द्रष्टा श्रोता वक्ता कर्ता भोक्ता भवत्यहङ्कारः स्वयमेतद्विकृतीनां साक्षी निर्लेप एवात्मा आत्मनः साक्षिमातृत्वं न कर्तृत्वं न भोक्तृता रविवत् प्राणिभिर्लोके क्रियमाणेषु कर्मसु
नैहर्कः कुरुते कर्म न कारयति जन्तवः स्वस्वभावानुरोधेन वर्तन्ते स्वस्वकर्मसु तथैव प्रत्यगात्मापि रविर्निष्क्रियात्मना उदासीनतयैवास्ते देहादीनां प्रवृत्तिषु अज्ञात्वैवं परं तत्त्वं मायामोहितचेतसः स्वात्मन्यारोपयत्येतत् कर्तृत्वाद्यन्यगोचरम् आत्मस्वरूपमविचार्य विमूढबुद्धिरारोपयत्यखिलमेतदनात्मकार्यम् स्वात्मन्यसङ्गचिति निष्क्रिय एव चन्द्रे दूरस्थमेघकृत धावनवद्भ्रमेण आत्मानात्मविवेकं स्फुटतरमग्रे निवेदयिष्यामः इममाकर्णय विद्वन् जगदुत्पत्तिप्रकारमावृत्य पञ्चीकृतेभ्यः खादिभ्यो भूतेभ्यस्त्वीक्षयेषितुः समुत्पन्नमिदं स्थूलं ब्रह्माण्डं सचराचरम् व्रीह्याद्योषधयः सर्वा वायुतेजोऽम्बुभूमयः सर्वेषामप्यभूदन्नं चतुर्विधशरीरिणाम् केचिन्मारुतभोजनाः खलु परे चन्द्रार्कतेजोषणाः केचित्तोयकणाशिनोपरिमिताः केचित्तु मृद्भक्षकाः केचित्पर्णशिलातृणादनपराः केचित्तु मांसाशिनः केचिद्ब्रीह्यवान्नभोजनपरा जीवन्त्यमी जन्तवः जरायुजाण्डजस्वेदजोद्भिजाद्याश्चतुर्विधाः स्वस्वकर्मानुरूपेण जातास्तिष्ठन्ति जन्तवः यत्र जाता जरायुभ्यः स्ते नराद्या जरायुजाः अण्डजास्ते स्युरण्डेभ्यो जाता ये बिहगादयः स्वेदाज्जाताः स्वेदजास्ते यूकालुक्षादयोऽपि च भूमिमुद्भिद्य ये जाता उद्भिजास्ते द्रुमादयः इदं स्थूलबभुर्जातं भौतिकं च चतुर्विधं सामान्येन समिष्टस्य देकधीविषयत्वतः एतत् समष्ट्यवच्छिन्नं चैतन्यं फलसंयुतं प्राहुर्वैश्वानर इति विराडिति च वैदिकाः वैश्वानरो विश्वनरे स्वात्मत्वेनाभिमानतः विराट् स्यात् विविधत्वेन स्वयमेव विराजनात् चतुर्विधं भूतजातं तत्तज्जातिविशेषतः नैकधीविषयत्वेन पूर्ववद्व्यष्टिरिष्यते साभासं व्यष्ट्युपहितं तत्तादात्म्यमुपागतं चैतन्यं विश्व इत्याहुर्वेदान्तनयकोविदाः विश्वोऽस्मिन् स्थूलदेहेऽत्र स्वाभिमानेन तिष्ठति यतस्ततो विश्व इति
नाम्ना सार्थो भवत्ययम् व्यष्टिरेषास्य विश्वस्य भवति स्थूलविग्रहः उच्यतेन्न विकारित्वात् कोशोऽन्नमय इत्ययम् देहोऽयं पितृभुक्तान्न विकारात् शुक्लशोणितात् जातः प्रवर्धतेऽन्नेन तदभावे विनश्यते तस्मादन्न विकारित्वे नायमन्नमयो मतः आच्छादकत्वादेतस्य प्यसेः कोशवदात्मनः आत्मनः स्थूलभोगानामेतदायतनं विदुः शब्दादिविषयान् भुङ्क्ते स्थूलान् स्थूलात्मनि स्थितः बहिरात्मा ततस्थूल भोगायतनमुच्यते इन्द्रियैरुपनीतानां शब्दादीनामयं स्वयं देहेन्द्रियमनोयुक्तो भोक्तेत्याहुर्मनीषिणः एकादशद्वारवतीह देहे सौधे महाराज इवाक्षवर्गैः संसेव्यमानो विषयोपभोगानुपाधिसंस्थो बुभुषेयमात्मा ज्ञानेन्द्रियाणि निजदैवत चोदितानि कर्मेन्द्रियाण्यपि तथा मन आदिकानि स्वस्वप्रयोजनविधौ नियतानि सन्ति यत्नेन किङ्करजना इव तं भजन्ते यत्रोपभुङ्क्ते विषयान् स्थूलानेष महामतिः अहं ममेति सैषास्यावस्था जागृतितीर्यते एतत्समष्टिव्यष्ट्योश्चोभयोरप्यभिमानिनोः तद्विश्ववैश्वानरयोरभेदः पूर्ववन्मतः स्थूलसूक्ष्म कारणाख्या प्रपञ्चा ये निरूपिताः ते सर्वेऽपि मिलित्वैकः प्रपञ्चोऽपि महान् भवेत् महाप्रपञ्चावच्छिन्नं विश्वप्राज्ञादिलक्षणं विराडाधीशपर्यन्तं चैतन्यं चैकमेव तत् यदनाद्यन्तमव्यक्तं चैतन्यमजमक्षरं महाप्रपञ्चेन सह विविक्तं सदयोऽग्निवत् तत्सर्वं खल्विदं ब्रह्मेत्यस्य वाक्यस्य पण्डितैः वाच्यार्थ इति निर्णीतं विविक्तं लक्ष्य इत्यपि स्थूलाद्यज्ञानपर्यन्तं कार्यकारणलक्षणं दृश्यं सर्वमनात्मेति विजानीहि विचक्षण अन्तःकरणतद्वृत्ति दृष्टिनित्यमविक्रियं चैतन्यं यत्तदात्मेति बुद्ध्या बुध्यस्व सूक्ष्मया एष प्रत्यक्स्वप्रकाशो निरंशो संगः शुद्धः सर्वदैकस्वभावः नित्याखण्डानन्दरूपो निरीह साक्षी चेता केवलो निर्गुणश्च नैव प्रत्यग्जायते वर्धते नो
किञ्चिन्नापक्षीयते नैव नाशम् आत्मा नित्यः शाश्वतोऽयं पुराणो नासौ हन्यो हन्यमाने शरीरे जन्मास्तित्वविवृद्धयः परिणतिश्चापक्षतिर्नाशनम् दृश्यस्यैव भवन्ति षड्विकृतयो नानाविधा व्याधयः स्थूलत्वादिजनीलताद्यपि मितिर्वर्णाश्रमादिप्रधा दृश्यन्ते बपुषो न चात्मन इमे तद्विक्रिया साक्षिणः अस्मिन्नात्मन्यनात्मत्व मनात्मन्यात्मतां पुनः विपरीततयाध्यस्य संसरन्ति विमोहतः भ्रान्त्या मनुष्योऽहमहं द्विजोऽहं तज्योऽहमज्योऽहमतीव पापी भ्रष्टोऽस्मि शिष्टोऽस्मि सुखी च दुःखी इत्येवं विमुह्यात्मनि कल्पयन्ति अनात्मनो जन्म जरा मृति क्षुधा तृष्णा सुखक्लेशमयादिधर्मान् विपर्ययेण यतथा विधेस्मि नारोपयन्त्यात्मनि बुद्धिदोषात् भ्रान्त्या यत्र यदध्यासस्तत्कृतेन गुणेन वा दोषेणाप्यणुमात्रेण स न संबध्यते क्वचित् किं मरुन्मृगतृष्णाम्बु पूरेणार्द्रत्वमृच्छति दृष्टिसंस्थितपीतेन शङ्खः पीतायते किमु बालकल्पितनैल्येन व्योम किं मलिनायते शिष्यः प्रत्यगात्मन्यविषये नात्माध्यासः कथं प्रभो पुरोदृष्टे हि विषयेऽध्यस्यन्ति विषयान्तरम् तद्दृष्टं शुक्तिरज्वादौ सादृश्याद्यनुबन्धतः परत्र पूर्वदृष्टस्यावभासः स्मृतिलक्षणः अध्यासः स कथं स्वामिन् भवेदात्मन्यगोचरे नानुभूतः कदाप्यात्मा ननुभूतस्य वस्तुनः सादृश्यं सिद्ध्यति कथमनात्मनि विलक्षणे अनात्मन्यात्मताध्यासः कथमेष समागतः निवृत्तिः कथमेतस्य केनोपायेन सिद्ध्यति उपाधियोग उभयोः सम एवेष जीवयोः जीवस्यैव कथं बन्धो नेश्वरस्यास्ति तत्कथम् एतत्सर्वं दयादृष्ट्या करामलकवत्स्फुटं प्रतिपादय सर्वज्ञ श्रीगुरो करुणानिधे श्रीगुरुः न सावयव एकस्य नात्मा विषय इष्यते अस्यास्मत्प्रत्ययार्थत्वात् अपरोक्षाच्च सर्वशः प्रसिद्धिरात्मनोऽस्त्येव न कस्यापि च दृश्यते प्रत्ययो नाहमस्मीति न ह्यस्ति
प्रत्यगात्मनि न कस्यापि स्वसद्भावे प्रमाणमभिकाङ्क्षते प्रमाणानां च प्रामाण्यं यन्मूलं किन्तु बोधयेत् मायाकार्यै स्थिरो भूतो नैषात्मानुभूयते मेघवृन्दैर्यथा भानुस्तथाय महमादिभिः पुरस्थ इव विषये वस्तुन्यध्यस्यतामिति नियमो न कृतः सद्भिर्भ्रान्तिरेवात्र कारणम् दृगाद्यविषये व्योम्नि नीलतादि यथा बुधाः अध्यस्यन्ते तथैवास्मिन्नात्मन्यपि मतिभ्रमात् अनात्मन्यात्मताध्यासे न सादृश्यमपेक्षते पीतोऽयं शङ्ख इत्यादौ सादृश्यं किमपेक्षितम् निरुपाधिभ्रमे स्वस्मिन् नैवापेक्षा प्रदृश्यते सोपाधिष्वेव तद्दृष्टं रज्ज सर्पभ्रमादिषु तथापि किञ्चिद् वक्ष्यामि सादृश्यं शृणु तत्परः अत्यन्तनिर्मलः सूक्ष्म आत्मायमतिभास्वरः बुद्धिस्तथैव सत्त्वात्मा सा भासा भास्वरामला सान्निध्यादात्मवद्भाति सूर्यवत् स्फटिको यथा आत्माभासं ततो बुद्ध्याभासं ततो मनः अक्षाणि मन आभासान्यक्षाभासमिदं वपुः अत एवात्मता बुद्धिर्देहाक्षादामनात्मनि मूढानां प्रतिबिम्बादौ बालानामिव दृश्यते सादृश्यं विद्यते बुद्धा बात्मनोऽध्यासकारणम् अनात्मन्यहमित्येव योऽयमध्यास ईरितः स्यादुत्तरोत्तराध्यासे पूर्वपूर्वस्तु कारणम् सुप्तिमूर्च्छोत्थितेष्वेव दृष्टः संसारलक्षणः अनादिरेषा विद्यातः संस्कारोऽपि च तादृशः अध्यासबाधागमनस्य कारणं शृणु प्रवक्ष्यामि समाहितात्मा यस्मादिदं प्राप्तमनर्थजातं जन्माप्ययव्याधि जरादिदुःखम् आत्मोपाधेरविद्याया अस्ति शक्तिद्वयं महत् विक्षेप आवृत्तिश्चेति याभ्यां संसार आत्मनः आवृत्तिस्तमसः शक्ति तद्व्यावरणकारणं मूला विद्येति सा प्रोक्ता यया सम्मोहितं जगत् विवेकवानप्यतियौक्तिकोऽपि श्रुतात्मतत्त्वोऽपि च पण्डितोऽपि शक्त्या यया संवृतबोधदृष्टि रात्मानमात्मस्थमिमं न वेद विक्षेपनाम्नी रजसस्तु शुक्तिः प्रवृत्तिहेतुः पुरुषस्य नित्यं स्थूलादिलिङ्गान्तमशेषमेतत्
यया सदात्मन्यसदेव सूयते। निद्रा यथा पुरुषमप्रमत्तं समावृणोति यमपि प्रतीचं तथा वृणोत्यावृत्तिशक्तिरन्तर्विक्षेपशक्तिं परिजृम्भयन्ति। शक्त्या महत्या वर्णाभिधानया समावृते सत्यमलस्वरूपे पुमाननात्मन्यहमेष एवेत्यात्मत्वबुद्धिं विदधाति मोहात्। यथा प्रसुप्ति प्रतिभासदेहे स्वात्मत्वधीरेश तथा ह्यनात्मनः। जन्माप्ययक्षुद्भय तृड् श्रमादि नारोपयत्यात्मनि तस्य धर्मान्। विक्षेपशक्त्या परिचोद्यमानः करोति कर्माण्युभयात्मिकानि। भुञ्जान एतत्फलमप्युपात्तं परिभ्रमत्येव भवाम्बुराशौ। अध्यासदोषात् समुपागतोऽयं संसारबन्ध प्रबलप्रतीचः। यद्योगतः क्लिश्यति गर्भवास जन्माप्ययक्लेशभयैरजस्रम्। अध्यासो नाम खल्वेष वस्तुनो योऽन्यथाग्रहः। स्वाभाविकभ्रान्तिमूलं संश्रितेरादिकारणम्। सर्वानर्थस्य तद्बीजं योऽन्यथाग्रह आत्मनः ततः संसारसम्पातः सन्ततक्लेशलक्षणः। अध्यासादेव संसारो नष्टेऽध्यासेन दृश्यते। तदेतदुभयं स्पष्टं पश्यत्वं बद्धमुक्तयोः। बद्धं प्रवृत्तितो विद्धि मुक्तं विद्धि निवृत्तितः। प्रवृत्तिरेव संसारो निवृत्तिर्मुक्तिरिष्यते।